त्रिपादस्यामृतम् दिवे त्रिपादोर्ध्वो जयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामत् साशनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवानिज्ञमतम् वद वसन्तो अस्यासैराज्यम् रेष्म इद्भः शरद्धवे सप्तास्यासन्परिषः त्रिसप्तसमिधः कृणाः देवायज्ञम् तन्वानाः अबद्धन् पुरुषम् वशम् तैयज्ञम् वर्षि प्रोक्षन् पुरुषम् जातमग्रदः तेन देवा अगजन्त साध्यारुणजश्चरे तस्माद्यज्ञात् सर्वहुतः सम्भृणम् वृषराज्यम् पशोगस्ताविष्टक्रेवारुव्यान् आरण्यान् ग्राम्याश्चरे तस्माद्यज्ञात् सर्वहुतः ऋतस्वामानुजज्ञरे छन्दाकम् जजग्निरे तस्मात् यजस्तस्मादजायत तस्मादष्टा अजायन्त एके च भजानरः रामो हरद्गिरे तस्माज्जात अजावयः यत्पुरुषम् व्यदधुः कतिधा व्यकल्पयन् मुखम् किमस्य गौ बाहो कावोरोपादावुच्छेदे ब्राह्मणोऽस्य वनमासेत् बाहोराजन्यः कृतः ऊरोदरस्य निर्दैष्यः पद्भ्यागम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रेष्ठाद्यौ समवर्तत पद्भ्याम् भूमिर्दशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहवेदम् पुरुषम् महान्तम् आदित्यवर्णम् नमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनिगदास्ते धाता पुरस्ताद्यमुदाजहार शक्रस्त्रविद्वान् प्रतिशश्चरस्रः तमेवम् विद्वानमृतरिह भवति नान्यः पन्था अननाविद्यते यज्ञेन यज्ञमगजन्तु देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सदन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिवीरसाच्च विश्वकर्मणः समवर्तकाधि तस्य तष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तपसः परस्तात् तमेवम् विद्वानमृतरिह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विचारते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्यः आगमति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे ऋतम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीष्टने लक्ष्मीष्टपत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाणा अमुम् मनिषाणा सर्वम् मनिषाणा तच्छय्योरारुणीमहे गातुम् यज्ञाय गातुम् यज्ञवदते दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् षण्णास्तुद्विपदे षण्चतुष्पदे ॐ शान्तिः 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 जातवेदसे सुरमापसोपमराति जगोदजः निवेदः स नः परषदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसाज्जलन्तीम् वैरोचनीम् कर्मफले सुदुष्टा दुर्गाम् देवीकम् शरणमहम् प्रपद्ये सुदर्शदर्शे नमः अग्ने त्वम् पारजानव्यो अस्मान् स्वस्तिभिर्दुर्गाणि विश्वा पूष्टवृक्षे बहुलान उर्वी भवतोकाजतरजा ऋषयोः पुष्टादिनो दुर्गः जातवेदस्तन्हन्दनावादरुणादिवर्षे अग्ने अत्र मन्मनसा गृणानो अस्माकम् बोध्यविदातनूनाम् पृतदाचिदगुम् सहमानमुग्रमग्निगुम् हुवेम परमात्सधस्थात् स्तनः परषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सुनाच्चहो जानव्यश्च सत्सि स्वाञ्जाग्ने तर्वम् विप्रजस्वास्मभ्यन्तसौभगमाविदस्व गोभिर्जुष्टमगिजोनिषिक्कन्दवेन्द्रविष्णोरुणसन्दरेम
नागस्य पृष्ठमविदम् वदानो वैष्णवे लोक इह वाजगन्ताम् कात्यायनाय विद्महे रण्यकुमार धीमहि तन्नो दुर्गिः प्रचोदयात् हिरण्यवर्णाम् हरिणीम् सुवर्णरजनस्रजाम् चन्द्राम् हिरण्मदीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देडङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रसमध्याम् हस्तिराजप्रबोधिनीम् श्रियम् देवीमुपह्वडे श्रीर्मा देवी जुषराम् कांसोऽस्मिनाम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वडे श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवदुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्चताम् ताम् वृणे आदित्यवर्णेन वसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तुमाजान्तराजाश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षत्रिपासावनाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् सर्वान्यर्णुत मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरेषणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपह्वडे श्रियम् मनसः कामवाकोटिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मरिश्रीश्वगताञ्जसः कर्दमेन प्रजा भूता परिसम्भवकर्दमा श्रियम् वासज मे कुले मातरम् पद्ममालिनीम् आपस्सृजन्तुस्तिग्धानि चिक्लीनवसमे गृहे निजदेवीम् मातरम् श्रियम् वासज मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आर्द्राम् यः करणीयष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योश्वान्विन्देजम् पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आभिर्गीर्भिर्यजतो न ऊनमाप्यायज हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भोरिष्ठभाजो अथ ते स्यामा ब्रह्म प्रावादिष्वतन्नो माहासेत् ॐ शान्तिः शान्तिः हरिः ॐ नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च जनमस्ताम्राय ताम्राय नमश्च जनमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः च नमो नमश्च जनमः शङ्गाय शङ्गाय नमश्च जनमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च जनम उग्रायोग्राय नमश्च जनम उग्राय नम उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च
उग्राय च चोग्रायोग्राय च भीमाय भीमाय चोग्रायोग्राय च भीमाय च भीमाय भीमाय च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः च नमो नमश्च च नमो अग्रे वधाय नमश्च च नमो अग्रे वधाय नमो अग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च अग्रे वधाय च दूरे वधाय च अग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय च दूरे वधाय च दूरे वधाय च दूरे वधाय च दूरे वधाय च वधाय च दूरे वधाय च दूरे वधाय च नमो नमश्च दूरे वधाय य च नमः दूरे वधायेति दूरे वधाय च नमो नमश्च च नमो हन्त्रे नमश्च च नमो हन्त्रे नमो हन्त्रे नमो हन्त्रे च हन्त्रे नमो हन्त्रे च हन्त्रे च हन्त्रे च हनीयसे च हन्त्रे च हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे च नमो नमश्च हनीयसे च नमः च नमो नमश्च च नमो वृक्षेभ्यो नमश्च च नमो वृक्षेभ्यः नमो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो हरिकेशेभ्यो नमस्ताराय नमो हरिकेशेभ्यो नमस्ताराय हरिकेशेभ्यैति हरिकेशेभ्यः नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमः ताराय नमो नमस्ताराय नमः शम्भवे नमस्ताराय नमः शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च मयो भवे च शम्भवे च मयो भवे शम्भव इति शम्भवे च मयो भवे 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 च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च शङ्कराय नमश्च नमः शङ्कराय नमः शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च मयस्कराय च शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय च मयस्कराय च नमो नमश्च मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च नमः शिवाय नमश्च नमः शिवाय नमः शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय च शिवतराय च शिवाय च शिवतराय
शिवतराय शिवतराय च शिवतराय च शिवतराय शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय च नमो नमश्च नमस्तीर्थ्याय तीर्थ्याय नमश्च नमस्तीर्थ्याय मे जीवातुर्जीवातुर्मे मे जीवातुश्च जीवातुर्मे मे जीवातुश्च जीवातुश्च जीवातुर्जीवातुश्च मे च जीवातुर्जीवातुश्च मे च मे च मे दीर्घायुत्वम् दीर्घायुत्वम् मे च मे दीर्घायुत्वम् मे दीर्घायुत्वम् दीर्घायुत्वम् मे दीर्घायुत्वम् च दीर्घायुत्वम् मे दीर्घायुत्वम् च दीर्घायुत्वम् च दीर्घायुत्वम् दीर्घायुत्वम् च मे च दीर्घायुत्वम् दीर्घायुत्वम् च मे दीर्घायुत्वमिति दीर्घायुत्वम् च मे च मेन मित्रमनमित्रम् मे च मेन मित्रम् मेन मित्रमनमित्रम् मे मेन मित्रम् च जानमित्रम् मे मेन मित्रम् च अनमित्रम् च जानमित्रमनमित्रम् च मे जानमित्रमनमित्रम् च मे च मे भयमभयम् मे च मे भयम् मे भयमभयम् मे भयम् च भयम् मे भयम् च अभयम् च भयमभयम् च मे च भयमभयम् च मे सुगम् मे च मे सुगम् मे सुगम् सुगम् मे सुगम् च सुगम् मे सुगम् च सुगम् च सुगम् सुगम् च मे च सुगम् सुगम् च मे सुगमिति सुगम् च मे च मे शयनगुम् शयनम् मे च मे शयनम् मे शयनगुम् शयनम् मे शयनम् च शयनम् मे शयनम् च शयनम् च शयनगुम् शयनम् च मे च शयनगुम् शयनम् च मे च मे सूषा सूषा मे च मे सूषा मे सूषा सूषा मे सूषा च सूषा मे सूषा च सूषा च सूषा सूषा च मे च सूषा सूषा च मे सूषेति सूषा च मे च मे सुदिनगुम् सुदिनम् मे च मे सुदिनम् मे सुदिनगुम् सुदिनम् मे सुदिनम् च सुदिनम् मे सुदिनम् च सुदिनम् च सुदिनगुम् सुदिनम् च मे च सुदिनगुम् सुदिनम् च मे सुदिनमिति सुदिनम् च मे च मे मयिति मे त्र्यम्बकम् यजामह इत्याह मृत्योर्मुक्षीयमामृतादिवा भीतदाः उत्किरन्ते भगस्य लेप्सन्ते मोते कृत्वा सजन्ते यथा जनय्यते वसङ्करोते तादृगेव तत् एष ते रुद्रभागरित्याह निरवत्यै अप्रतीक्षमायन्ते अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवाहेते लोकाच्यवन्ते अमृते सत्ये प्रतिष्ठिता अथर्वपितुम् मे गोपाय रसमन्नमिहाजुषे अतप्ताजोषीततनो अभिषन्नः पितुम् गृणो षड्गस्य पशोन्मे मे गोपाय ये च चतुष्पदः अष्टाशभाश्च य इहाग्ने ये चैकशभा आशुगाः सप्रथसभाम् मे गोपाय ये च सभ्याः सभासदः तानिन्द्रजावतः कुरु सर्वमाजुरुपासता अहे बुद्धियमन्द्रम् मे गोपाय यवृषजस्त्रैविदा विदुः रचः सामातिजजोगुंषे साहि श्रीरमृता सताम् विराजमेव तैराप्ता यजमानो वरुन्धे एकादश दशता लभ्यन्ते
एकादशाक्षरात्रष्टुप त्रैष्टभाः पशवः पशुदेवावरुन्धे वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मान्नानारूपाः पशवः बहुरूपा भवन्ति तस्माद्बहुरूपाः पशवः समृद्धै सोमो वा एतस्य राज्यमादत्ते यो राजा सन्द्राज्यो वा सोमेन यजते देवसुगामेतानि हवीगुंसि भवन्ति एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रयच्छन्ति त एनम् पुनः सुवन्दे राज्याय देवसो राजा भवति तानापि देवासो नावेगने सुपायनो भवा साजसवानाः सवस्ताये युञ्जन्त्यस्या काम्याहारे भेपक्षाशाराधे शोणाधृष्णो नृवासा ॐ इषेत्वोर्जेत्वा भाजवस्थो भाजवस्थदेवो वः सविता यदुश्रेष्ठतमाय कर्मणे ॐ ब्रह्मन् ब्रह्मन्ना ब्रह्मन् ब्राह्मणो ब्राह्मणो ब्रह्मन्ना ब्रह्मन् ब्राह्मणः ब्रह्मन् ब्राह्मणो ब्राह्मणो ब्रह्मन् ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि ब्राह्मणो ब्रह्मन् ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि जायतां जायतां ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि जायतां ब्रह्मवर्चसि जायतां जायतां ब्रह्मवर्चसि जायतामा जायतां ब्रह्मवर्चसि ब्रह्मवर्चसि जायतामा ब्रह्मवर्चसीति ब्रह्मा वर्चसि जायतामा जायतां जायतामास्मिन्नस्मिन्ना जायतां जायतामास्मिन् आस्मिन्नस्मिन्नास्मिन् राष्ट्रे राष्ट्रेऽस्मिन्नास्मिन् राष्ट्रे अस्मिन् राष्ट्रे राष्ट्रेऽस्मिन्नस्मिन् राष्ट्रे राजन्यो राजन्यो राष्ट्रे राजन्यः राष्ट्रे राजन्यो राजन्यो राष्ट्रे राष्ट्रे राजन्यै सव्यै सव्यो राजन्यो राष्ट्रे राजन्यै सव्यः राजन्यै सव्यै सव्यो राजन्यो राजन्यै सव्यः शूरः शूरै सव्यो राजन्यो सव्यः शूरः सव्यः शूरः शूरै सव्यै सव्यः शूरो महारथो महारथः शूरै सव्यै सव्यः शूरो रथः शूरो महारथो महारथः शूरः शूरो महारथो जायतां जायतां महारथः शूरः शूरो रथो जायतां महारथो जायतां जायतां महारथो महारथो जायतां दोग्ध्री जायतां महारथो महारथो जायतां दोग्ध्री महारथ इति महारथः जायतां दोग्ध्री दोग्ध्री जायतां जायतां दोग्ध्री धेनुर्धेनुर्दोग्ध्री जायतां धेनुः दोग्ध्री धेनुर्धेनुर्दोग्ध्री दोग्ध्री धेनुर्वोढा वोढा धेनुर्दोग्ध्री धेनुर्वोढा धेनुर्वोढा वोढा धेनुर्धेनुर्वोढा नड्वान नड्वान वोढा धेनुर्धेनुर्नड्वान वोढा नड्वान नड्वान वोढा वोढा नड्वानाशुराशुर नड्वान वोढा वोढा नड्वानाशुः
अनड्वानाशुराशुर नड्वान नड्वानाशु सप्ति सप्तिराशुर नड्वान नड्वानाशु सप्ति आशु सप्ति सप्तिराशुराशु सप्ति पुरंधे पुरंधे सप्तिराशुराशु सप्ति सप्ति पुरंधे पुरंधे सप्ति सप्ति पुरंधरियोषा योषा सप्ति पुरंधरियोषा पुरंधरियोषा योषा पुरंधे पुरंधरियोषा जिष्टुर्जिष्टुर्योषा पुरंधे पुरंधरियोषा जिष्णु योषा जिष्णुर्जिष्णुर्योषा योषा जिष्णुरथेष्ठा रथेष्ठा योषा जिष्णुरथेष्ठा जिष्णुरथेष्ठा रथेष्ठा जिष्णुर्जिष्णुरथेष्ठा सभे सभेजोरथेष्ठा जिष्णुर्जिष्णुरथेष्ठा सभेजः रथेष्ठा सभे सभेजो रथेष्ठा रथेष्ठा योजुबा सभेजो रथेष्ठा रथेष्ठा सभेजो युवा रथेष्ठा इति रथे स्थाः सभेजो युवा सभेय सभेजो युवा युवा सभेय सब यो युवा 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 युवास्या युवा युवास्या आस्यास्यास्य यजमानस्य नस्यास्यास्य यजमानस्य अस्य यजमानस्य यजमानस्यास्यास्य यजमानस्य वीरो वीरो यजमानस्य वीरः यजमानस्य वीरो वीरो यजमानस्य वीरो जायतां जायतां वीरो यजमानस्य वीरो जायतां वीरो जायतां जायतां वीरो वीरो जायतां निकामे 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 जायतां वीरो जायतां निकामे निकामे जायतां निकामे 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 जायतां जायतां निकामे निकामे नो नो निकामे निकामे जायतां निकामे निकामे नः निकामे निकामे नो नो निकामे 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 नः पर्जन्यो नो निकामे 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 नः पर्जन्यः निकामे निकाम इति निकामे निकामे नः पर्जन्यो नो नः पर्जन्यो वर्षतु वर्षतु पर्जन्यो नो नः पर्जन्यो पर्जन्यो वर्षतु वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलिन्यः फलिन्यो वर्षतु पर्जन्य वर्षतु फलिन्यः वर्षतु फलिन्यः फलिन्यो वर्षतु वर्षतु फलिन्यो नो नः फलिन्यो वर्षतु वर्षतु फलिन्यो नो नः फलिन्यः फलिन्यो न ओषधय ओषधयो नः फलिन्यः फलिन्यो न ओषधयः न ओषधय ओषधयो नो न ओषधयः पच्यन्ताम् मोषधयो नो न ओषधयः पच्यन्ताम् ओषधयः पच्यन्ताम् पच्यन्ताम् ओषधय ओषधयः पच्यन्ताम् योगक्षेमो ओषधयः पच्यन्ताम् योगक्षेमः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्ताम् पच्यन्त योगक्षेमो नो नो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो नः कल्पताम् कल्पताम् नो योगक्षेमो क्षेमो नः कल्पताम् योगक्षेम इति योगक्षेमः नः कल्पताम् कल्पताम् नो नः कल्पताम् कल्पतामिति कल्पताम् कल्पते हवै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते अजरुद्रा चतुचक्रमुख्यते विजयैराराधिते देवते गजया नीडित कुङ्कुमाम्बुजपते गौरी रमा सुन्नुते निजदासार्थे हरे सुधांशुमकुटे नेत्रत्रये सादरम् त्रिजगत्पावनि सामवेदमुतलम् देवि त्वमाकर्णया सामवेदपारायण ॐ नमस्तौ होग्नायि ओजाथायि
गृणान्तायिदे वाकृष्टयाः आमायेह त्रामर्दया होयिडा ॐ देवि त्वामहमाश्रयामि सततं दीनत्वविच्छित्तये सर्वाम्नाय पुराणशास्त्रपटले स्वारस्य बोधाय च वाग्देवि प्रतिवादिभिः करवजः प्रागल्भ्यते सादरम् वाक्सिद्ध्यर्थमथर्वणश्रुतिमिमां वाणित्वमाकर्णया अथर्ववेदपारायण हरिः ओम् भवात् सर्वौ मृडतम् माभियातम् भूतपति पशुपति नमो वाम् प्रतिहितामायताम् मा विस्राष्टम् मा हिंसिष्टम् त्वमा चतुष्पदः सुनेक्रोष्ट्रे मा शरीराणिकर्ता मलिक्लावे भ्यो गृध्रेभ्यो ये च कृष्ण आविस्यवाः मक्षिकास्ते पशुपते वयांसि ते विघसे मा वेदन्त क्रन्दायते प्राणाययाश्च ते भवरूपायः हरिः ओम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स